अग्रे किं भविष्यति नाम आषाढमासस्य स्पर्धा द्वितीयवारं सम्यक् खलु गणे मया स्थापितं। गतवर्षस्य विजेतारः अपि अहं प्रदर्शयामि किञ्चित् अग्रे, परन्तु आगामि आषाढमासे अधुना ज्येष्ठमासः अस्ति खलु, द्वित्रिदिनानि अनन्तरम् आषाढमासः आरभ्यते। आषाढमास आरभ्य शुक्लपक्ष प्रतिपद आरभ्य श्रवणमासपर्यन्तं श्रवणमासस्य शुक्लपक्षपर्यन्तं एकमासं प्रचलति एषा स्पर्धा। किं करणीयम् इत्युक्ते एवं प्राम्प्ट् रूपेण कण्टेक्स्ट् अहं ददामि। दक्षिणाभिमुख्यां भित्त्याम् एकं सूक्ष्माकारं चित्रम् अस्ति। तस्य एकं रहस्यमस्ति। यदि त्वम् अर्धनिशायां रहस्यभेद इति 3 वारम् उच्चैः वदसि चेत् त्वं चित्रलोकं प्रवेष्टुं शक्नोषि। चित्रलोकस्य नद्याः उत्तरणं कर्तुं नाविकस्य साहाय्यम् आवश्यकम्, परन्तु नाविकाय 5 रूप्यकाणि दातुं मा विस्मर। अधुना मध्यरात्रः अस्ति। त्वं 3 वारं रहस्यभेद इति आक्रोशिसि। अग्रे किं भविष्यति? न्यूनातिन्यूनं 20 वाक्यानि लिखित्वा कथां रचयतु। अवगतं वा? अहम् एकवारम् आङ्ग्लभाषायामपि वदामि। On the southern wall there is a small painting. अत्र स्थापितमस्ति खलु, एवं तस्य एकं रहस्यमस्ति। there is a secret. यदि त्वम् अर्धनिशायां in the middle of the night रहस्यभेद इति 3 वारम् उच्चैः वदसि, if you say रहस्यभेद 3 times, you can enter the पेण्टिङ्ग् वर्ल्ड्, चित्रलोकं प्रवेष्टुं शक्नोषि। चित्रलोकस्य नद्याः उत्तरणं कर्तुं टु क्रॉस् द रिवर् नाविकस्य साहाय्यम् आवश्यकम्। यू नीड् द हेल्प् आफ् द बोट्मैन्, परन्तु नाविकाय 5 रूप्यकाणि दातुं मा विस्मर। बट् डोण्ट् फर्गेट् टु पे द बोट्मैन् 5 rupees। नौ इट् इस् मिड्ल् आफ् द नैट्। अधुना मध्यरात्रः अस्ति। त्वं 3 वारं रहस्यभेद इति आक्रोशसि। अग्रे किं भविष्यति? सो यू हैव टू बिल्ड द स्टोरी। दिस् इस् द इनिशियल कंटेक्स्ट। You have to build the story minimum 20 sentences and submit it to samyakkhalu@gmail.com. अवगतं वा? स्वकथां samyakkhalu@gmail.com वैपत्रसङ्केतं प्रति समर्पयतु। स्पर्धा आषाढ शुक्लपक्ष आरभ्य शुक्लपक्ष श्रवणमासस्य पर्यन्तं प्रचलति। स्पर्धाजेयं धनमपि अस्ति। प्रथमपदं ये स्वीकरोति, यः स्वीकरोति 3600 रूप्यकाणि प्राप्नोति। नो चेत् तस्य मूल्यस्य कृते चौखम्बा पुस्तकापणात् इष्टग्रन्थाः। द्वितीयपदं 2600 rupees, तृतीयपदं 1600 rupees। नो चेत् चित्रकारस्य वर्णाः क्रेतुमपि शक्यते। मया अत्र स्थापितं लिङ्क्। अस्तु, स्पर्धायाः निर्णेता अस्ति श्रीमान् गाडी मनोजः इति। सः बेङ्गलूरु निवासी एव। दिव्यवाणी संस्कृतम् इति संस्था चालकः अस्ति। संस्कृतभाषाप्रियः, ईश्वरभक्तः, स्वाध्यायशीलः। सः एव games.sanskrit.dev एव निर्माता, तस्य निर्माता। अध्यापने रतः, संस्कृतभाषापोषणाय कटिबुद्धिश्च। गतवर्षस्य विजेताराः काव्या राघवेन्द्र, उषा लक्ष्मी भट्ट, उषा पद्मिनी वडिवेल, नमिता नागराज, राजीव सिंह पटेल गतवर्षस्य विजेतारः। अहम् आशा करोमि अस्मिन् वर्षे अपि बहुजनाः भागं स्वीकृत्य विजेतारः भविष्यन्ति इति।